चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नसानुसरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदिवालयैरभिवन्दितं चन्द्रशेखरमात्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं भस्मदिग्धकळेभरं भवनाशनं भवमव्ययं चन्द्रशेखरमात्रये मम किं करिष्यति वैयमः मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गसीकरसिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमः यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणं शैलराजसुता श्वेडनीलगळं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमात्रये मम किं करिष्यति वैयमः कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनेश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं का शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणं फलप्रदं मम किं करिष्यति वै यमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारुणभूहुताश न सोमपानिखिलाकृतिं चन्द्रशेखरमात्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूतसमन्वितं चन्द्रशेखरमात्रये मम किं करिष्यति वै यमः मृत्युपीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् పూర్ణమాయూరమిత ఇది ఆదరం చంద్రశేఖర ఏ తస్య ద ముక్తిమయత్నర్కండేయకృతీచంద్రశేఖరాష్టకం